ूत उवाच अवलिप्ता चिमैवम् त्वम् देवि ब्रूहिममाग्रतः त्रैलोक्ये कः पुमां तिष्ठेदग्रे शुम्भनिशुम्भयोः अन्येषामपि दैत्यानां सर्वे देवानवयुधि तिष्ठन्ति सम्मुखे देवि किम् पुनस्त्रीत्वमेकिका इन्द्राद्याः सकला देवास्तुर्येषान्न संयुगे शुम्भादीनाम् कथन्तेषाम् स्त्रीप्रयास्यसि सम्मुखम् सा त्वम् पार्श्वम् शुम्भनिशुम्भयोः केशाकर्षणनिर्धूतगौरवामागमिष्यसि देव्युवाच एवमेतद्बली शुम्भो निशुम्भश्चापि तादृशः किम् करोमि प्रतिज्ञामे यदनालोचिता पुरा सत्त्वम् गच्छमयोक्तन्ते यदेत्तत्सर्वमादृतः तदा सुरेन्द्राय स च युक्तम् करोतु यत् इति श्रीमार्कण्डेयपुराणे सावर्णिके मन्वन्तरे श्रीदेवीमाहात्म्ये देव्यादूतसंवादो नाम पञ्चमोऽध्यायः